श्रीगुरुभ्यो नमः। एवं प्राप्ते ब्रूमः प्रकृतिश्च उपादानकारणं च ब्रह्म अभ्युपगन्तव्यं। प्रकृतिश्च इत्यस्य व्याख्यानम् उपादानकारणं च। प्रकृतिशब्दः उपादानकारणे प्रसिद्धः। उपादानकारणं च ब्रह्म अभ्युपगन्तव्यं। निमित्तकारणं च न केवलं निमित्तकारणमेव। कस्मात् प्रतिज्ञादृष्टान्तौ श्रौतौ नोपरुध्येते प्रतिज्ञादृष्टान्तानुपरोधात्। कथं तत्र पाठः अस्ति? कस्मादित्यनन्तरं प्रतिज्ञादृष्टान्तानुपरोधात्। तदत्र लुप्तम् अस्मिन् पुस्तके। कस्मात् प्रतिज्ञादृष्टान्तानुपरोधात् तस्य व्याख्यानं प्रतिज्ञादृष्टान्तौ श्रौतौ। एवं प्रतिज्ञादृष्टान्तौ श्रौतौ। एवं प्रतिज्ञादृष्टान्तौ श्रौतौ नोपरुध्येते। यदि इत्युक्ते उपादानकारणमपि ब्रह्म इति यदि न अभ्युपगम्येत, इत्युक्ते अभिन्ननिमित्तोपादानकारणत्वं यदि न अभ्युपगम्येत तर्हि प्रतिज्ञा एवं दृष्टान्तश्च उपपन्नौ न स्याताम्। प्रतिज्ञा तावत् उततम आदेशम् अप्राक्ष्यो येन अश्रुतं श्रुतं भवत्यमतं मतम् अभिज्ञातं विज्ञातम् इति। छान्दोग्ये प्रतिज्ञाशब्देन इदमेव ग्राह्यम्। एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा प्रतिज्ञाशब्देन ग्राह्या। तत्र च एकेन विज्ञातेन सर्वम् अन्यत् अविज्ञातमपि विज्ञातं भवति इति प्रतीयते। तच्च उपादानकारणविज्ञाने सर्वविज्ञानं सम्भवति। तच्च उपादानकारणविज्ञाने सर्वविज्ञानं सम्भवत्युपादानकारण अव्यतिरेकात् कार्यस्य। तत्र एकस्मिन् विज्ञाते सर्वं विज्ञातम्, एकेन विज्ञातेन सर्वं विज्ञातम्। अस्य अर्थः एकविज्ञानमेव सर्वविज्ञानम्, एकविज्ञानप्रयुक्तं सर्वविज्ञानमिति न। तद्विषये विस्तरेण वक्तव्यमस्ति। द्वितीयाध्याये आगमिष्यति आरम्भणाधिकरणे, तदा वक्ष्यामः। इदानीं तु एतावता यथा ज्ञातं तावदेव ग्राह्यं। यदि निमित्तमन्यत् उपादानमन्यत् स्यात् तर्हि एकस्मिन् विज्ञाते अन्यत् अवशिष्यते इति कृत्वा ततो भिन्नम्। उपादानकारणे ज्ञाते निमित्तकारणम् अवशिष्यते, निमित्तकारणे ज्ञाते उपादानकारणम् अवशिष्यते इति कृत्वा एकविज्ञानेन सर्वविज्ञानं न उपपादितं स्यात्। उपादानकारणविज्ञाने सर्वविज्ञानं सम्भवत्युपादानकारण अव्यतिरेकात् सम्भवति उपादानकारण अव्यतिरेकात् कार्यस्य। उपादानकारणविज्ञाने सर्वविज्ञानं सम्भवति उपादानकारण अव्यतिरेकात् कार्यस्य। उपादानकारणेन सह अव्यतिरेको वर्तते कार्यस्य इति कृत्वा तदव्यतिरेकादेव उपादानकारणे ज्ञाते कार्यं ज्ञातं भवति। इदं कीदृशं ज्ञानम् इति एतत् सर्वं विस्तरेण वक्तव्यं। तदेव अग्रे वक्ष्यामि इत्युक्तम्। उपादानकारणज्ञानेन उपादेयस्य विज्ञानम् इति किं विवक्षितं? पश्चात् पश्यामः। तदर्थं सन्दर्भः आगमिष्यति। निमित्तकारणाव्यतिरेकस्तु कार्यस्य नास्ति किल। निमित्तकारणं व्यतिरिक्तमेव कार्यं लोके दृश्यते। लोके तक्षणः प्रासादव्यतिरेकदर्शनात् तक्षणः निमित्तकारणभूतस्य स्वनिर्मितप्रासादाद्यपेक्षया व्यतिरेक एव दृश्यते, न तु अव्यतिरेकः। दृष्टान्तोऽपि यथा सौम्यैकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं स्यात् वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यम् इत्युपादानकारणगोचरः एव आम्नायते। प्रतिज्ञापि तथैव, तस्य दृष्टान्तोऽपि तथैव। दृष्टान्तः कः दीयते? उपादानोपादेयभावस्थलमेव दृष्टान्तीक्रियते। यत्र उपादानोपादेयभावः प्रसिद्धः मृद्घटयोः, तदेव स्थलं तत्र दृष्टान्तीक्रियते श्रुत्या। तथा एकेन लोहमणिना सर्वं लोहमयं विज्ञातं स्यात् एकेन नखनिकृन्तनेन सर्वं कार्ष्णायसं विज्ञातं स्यात् इति च। तथा अन्यत्रापि कस्मिन्नु भगवो विज्ञाते सर्वमिदं विज्ञातं भवति इति प्रतिज्ञा। यथा पृथिव्याम् औषधयः सम्भवन्ति इति दृष्टान्तः,
तथा आत्मनि खल्वरे दृष्टे श्रुते मते पृथिव्याम् औषधयः सम्भवन्ति तत्र उपादानोपादेय भावः विवक्षितः इति आत्मनि खल्वरे दृष्टे श्रुते मते विज्ञाते इदं सर्वं विज्ञातम् इति प्रतिज्ञा सर्वासु उपनिषत्सु इदमस्ति इति इदं मुण्डके स यथा दुन्दुभेर्हन्यमानस्य न बाह्यान् शब्दान् शक्नुयात् ग्रहणाय दुन्दुभेस्तु ग्रहणेन दुन्दुभ्याघातस्य वा शब्दो गृहीतः इति दृष्टान्तः। बृहदारण्यके अत्र कथम् उपपादनम् इत्युक्ते दुन्दुभेर्हन्यमानस्य न बाह्यान् शब्दान् शक्नुयात् ग्रहणाय दुन्दुभेस्तु ग्रहणेन नाम सामान्यरूपेण ग्रहणे विशेषस्यापि ग्रहणं भवति इत्याशयः। शब्दत्वेन ग्रहणे शब्दत्वेन अन्येषामपि ग्रहणं भवति। सर्वज्ञत्वं नाम तादृशमेव सर्वज्ञत्वम् अत्र विवक्षितम्। उपादान तावच्छेदकरूपेण सर्वस्य ज्ञानम् इदमेव विवक्षितमस्ति सर्वत्र। इदं च अव्यतिरेके सत्येव सम्भवति। बाह्यान् शब्दान् शक्नुयात् ग्रहणाय दुन्दुभेस्तु ग्रहणेन दुन्दुभ्याघातस्य वा शब्दो गृहीतः। दुन्दुभ्याघातः यदा श्रूयते तदानीं बाह्याः शब्दाः न श्रोतुं शक्यन्ते। अस्य अनेन शब्देन अभिभूतत्वात् इति भाति। सम्यगेव दुन्दुभ्याघातशब्दस्य शब्देन अभिभूतत्वात्। अनन्तरं श्रुतिर्वदति दुन्दुभेर्ग्रहणेन सर्वं गृहीतं भवति इति। दुन्दुभेर्ग्रहणेन सर्वं कथं गृहीतं भवति? अस्य इदं यथाश्रुतं तु अनुपपन्नमेव। दुन्दुभि शब्दस्य सम्यक् अवधानं दत्तं चेत् अन्यत् सर्वं गृहीतं भवति वा इत्युक्ते तत्र प्रसङ्गः तथैव अस्ति। तदनुसारेण यदा व्याख्यायते तदा एवमेव व्याख्यातव्यं। शब्दत्वेन सामान्यरूपेण यदा गृह्यते तदा तेन रूपेण अन्यदपि गृहीतं भवति इत्येव। क्वचित् शब्दविशेषः प्रदर्शितः। इदं छान्दोग्येपि तथैव अस्ति। उपादान उपादेय भावस्थलमेव दृष्टान्तीकृतम् अस्माभिरुक्तं। परन्तु मृद्घटस्थले तथा अग्रे दृष्टान्ताः कीदृशाः वर्तन्ते? यथा सौम्य एकेन नखनिकृन्तनेन इत्यस्ति। नखनिकृन्तनम् उपादेयं न तु उपादानं। नखनिकृन्तनम् इति तु उपादानं नास्ति। तत्रापि मृत्पिण्डः उपादानं नास्ति। सत्यं तदेव तात्पर्यं तदेव इति। पिण्डत्वेन रूपेण मृत्पिण्डस्यापि उपादानत्वं नास्ति। मृत्वेनैव उपादानत्वं। तर्हि किं भवति? कश्चित् पदार्थः प्रदर्शनीयः इत्येव। पिण्डत्वेन उपादानत्वं वर्तते इति विवक्षा न। शुद्धम् उपादानम् इति प्रदर्शयितुं शक्यते वा? न शक्यते खलु। शुद्धम् उपादानं प्रदर्श्यताम् इति पृष्टे किं शुद्धम् उपादानं नाम मृत्वावच्छिन्नमिति। मृत्वविशिष्टपदार्थः केनचित् रूपेण खलु लोके उपलभ्यते। भोः भवता पिण्डं प्रदर्श्यते, मृत् प्रदर्श्यताम् इति पृष्टे तर्हि चूर्णं प्रदर्श्यताम्। चूर्णं तु चूर्णं खलु, तत् मृत् न इति उच्यते। तत्रापि प्रश्नः एव। पिण्डे प्रदर्शिते यदि असन्तुष्टिः तर्हि चूर्णे प्रदर्शितेपि चूर्णत्वेन उपादानत्वं नास्ति। एवञ्च तदपि कार्यमेव इति। तदपि कार्यमेव मया पृष्टं तदानीं भवद्भिः एवं समाहितं। तत्र अस्माकं रीत्या किमस्ति? सत्कार्यवादरीत्या अथवा परिणामवादरीत्या चूर्णं प्रति पिण्डस्य उपादानत्वम् इत्यपि भवति। ज्ञायते वा? आरम्भवादरीत्या अतिसूक्ष्मम् अवयवं गृहीत्वा ततः प्रभृति आरम्भः, कार्यारम्भः इति वर्तते। तर्हि तत्र परमाणुपर्यन्तं विश्लेषे इति वैशेषिकाः वदन्ति खलु। परमाणुपर्यन्तं विश्लेषे जाते अनन्तरं नूतन अवयव्यारम्भः पाकादिस्थले इति वदन्ति। नैयायिकाः तथा न वदन्ति। अवयवीन्यपि पाकः वर्तते इति वदन्ति। अस्तु, सर्वथापि परमाणुपर्यन्तम् इति किञ्चिदस्ति। तदा आरभ्यैव उपादानपरम्परा इत्यस्ति। अत्र एवं व्यवस्था न वर्तते। पूर्वावस्था उत्तरावस्थां प्रति उपादानं तावदेव। पूर्वावस्था या कापि भवतु सा उत्तरावस्थां प्रति उपादानं पूर्वं पिण्डं भञ्जयित्वा चूर्णं क्रियते चेत् चूर्णं प्रति पिण्डस्य उपादानत्वं भवत्येव।
तद् पिण्डत्वेन वा चूर्णत्वेन वा इत्यपि नास्ति। पूर्वावस्था उत्तरावस्थां प्रति पूर्वावस्था इत्युक्ते पूर्वावस्थापन्नं द्रव्यम् उत्तरावस्थापन्नं द्रव्यं प्रति उपादानम् इत्येव व्यवस्था। इदम् अवगन्तव्यं। तत्र इदमपि अवगन्तव्यम्। अन्यत् उत्तरावस्थायां इदानीम् उत्तरावस्थापन्नं चूर्णम् उपादाने अस्ति वा तर्हि? किं ततः तेन अस्ति अस्ति तदेव अस्ति। तदेव वक्तुम् आरभे। पश्यतु, मृद्घटस्थलेपि मृत्पिण्डात् घटो जायते इत्यत्र पिण्डावस्था या भवति तस्याम् अवस्थायां घटः तत्र तादात्म्येन सूक्ष्मरूपेण अस्ति इति कथनस्य आशयकः। घटः अस्ति इत्येव। तर्हि घटः तथा नोपलभ्यते इत्युक्ते आवृतम् आवृतमिति केवलं वेदान्तिनां भाषा इत्येव न। आवृतम् इत्यस्य अर्थः कः? कम्बुग्रीवादिरूपेण तस्य अभिव्यक्तौ किञ्चित् प्रतिबन्धकं वर्तते। किं तद् आवरणम् इति पृष्टे पिण्डाकार एव आवरणं। पिण्डाकारः कश्चन दृश्यते खलु, सः कम्बुग्रीवादिमदाकारस्य आवरणं। तस्य पिण्डाकारस्य पिण्डात्मकः यः आकारः तस्य आकारस्य आवरणत्वं कल्पयामः। तस्मिन् आवरणे नष्टे घटो जायते इति। तद् आवरणनाशाय इव सामग्री। एवं सत्कार्यवादिनाम् उपपादनं वर्तते। इदं सर्वं मया इदानीं न वक्तव्यमस्ति। तत्र आरम्भणाधिकरणे आगमिष्यति। आरम्भणाधिकरणे सत्कार्यवादस्य उपपादनं वर्तते। साङ्ख्यग्रन्थे न लभ्यते, तेषां ग्रन्थे स्वल्पमेव लभ्यते। अत्रैव बहु पराक्रान्तम्। इदानीं घटनाशोत्तरं घटः पुनः उपादाने लीनः इति वक्तव्यम्। तदानीं मृत्पिण्डः न भवति। मास्तु तर्हि पूर्वावस्थायाम् उपादानानि अन्यदुपादानम् अत एव अन्यदुपादानं न। यतोहि पिण्डत्वेन रूपेण उपादानत्वं यदि स्यात् मृदः तदा भवताम् अयं प्रश्नः सङ्गच्छते। पिण्डत्वेन रूपेण उपादानत्वं न ब्रूमः, मृत्वेन खलु उपादानत्वं। मृत्वम् अस्ति वा न वा पश्चादपि पूर्वमपि? तर्हि मृच्चूर्णं प्रति कस्य उपादानत्वं? मृच्चूर्णं प्रति अन्यस्य ततः पूर्वावस्थायां यदा आसीत् तस्य उपादानत्वम् इत्येव। पश्यन्तु, पूर्वावस्थायां विद्यमानस्यापि मृत्वेन रूपेण तदेव मया वक्तुम् पिण्डत्वेन नास्ति। पिण्डं भङ्क्त्वा चूर्णं क्रियते इति यदा उच्यते तदा पिण्डावस्थापन्ना मृत् उपादानं चूर्णस्य। चूर्णं पिण्डीकृत्य पिण्डं क्रियते इत्यत्र चूर्णावस्थापन्ना मृत् पिण्डस्य उपादानं। न तु चूर्णत्वं वा पिण्डत्वं वा तत्र उपादानतावच्छेदकं न जातं। तावदेव एवं कल्पनीयं। तत्र या पूर्वावस्थायाम् उत्तरावस्था व्यतिरिक्तं किञ्चित् रूपम्, उत्तरावस्था असमानाधिकरणं किञ्चित् रूपं भवति खलु। उत्तरावस्था समानाधिकरणमपि रूपमस्ति, मृत्वम्। मृत्वम् इति यदस्ति उत्तरावस्था इति न घटत्वं स्वीक्रियताम्। अवस्था इति मया पदं प्रयुज्यते, परन्तु घटत्वं तत्र यदा आयाति घटत्वेन समानाधिकरणेन स्थातुं शक्यं किञ्चित् रूपमस्ति। तत् किं? मृत्वं। पिण्डत्वं नास्ति। पिण्डत्वं तु समानाधिकरणतया स्थातुं शक्यं रूपं न। एवञ्च असमानाधिकरणं यद् रूपं तत्र उपलभ्यते तदेव आवरणं। यतः घटस्तत्र वर्तते चेत् कुतो नोपलभ्यते इत्यस्य उत्तरं वक्तव्यम्। आवृतत्वात्। केन? तद् असमानाधिकरणेन येन केनापि रूपेण इति। घटत्व असमानाधिकरणेन येन केनापि रूपेण चूर्णत्वेन वा पिण्डत्वेन वा तस्य रूपस्य भञ्जनं कर्तुमेव कारकव्यापारः इति। एवं तस्य सत्कार्यवादस्य उपपादनम्। अस्तु, तद्विषये अग्रे विचारः भविष्यति। इदानीम् अग्रे गच्छामः। दुन्दुभिशब्देन अन्ये शब्दाः अभिभूताः भवन्ति। एवं शब्दत्वेन ग्रहणम् इत्येव विवक्षा। तत्र प्रदर्श्यमानस्तु शब्दविशेष एव। कुतः एवं शब्दसामान्यं प्रदर्शिताम् इत्युक्ते शब्दसामान्यमिति किं प्रदर्शयितुं शक्यते वा? नाम दुन्दुभिजन्यशब्दत्वं यदस्ति तत् समानाधिकरणं भवति शब्दत्वम्। आम्,
अतः सर्वशब्दसमानाधिकरणं शब्दत्वं शब्दत्वेन रूपेण गृह्यते चेत् सर्वे शब्दाः गृहीता भवन्ति। सर्वे शब्दाः गृहीता भवन्ति इत्युक्ते कथम्? एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा उच्यते। सामान्याकारेण सर्वेषां ग्रहणमेव विवक्षितं सर्वविज्ञानम् इत्यनेन। एतादृशं सर्वविज्ञानं क्व उपयुज्यते इत्यादिकम् इदानीं न पृच्छतु, पश्चात् पश्यामः। सर्वज्ञत्वं भवति, सर्ववित्त्वं न भवति। सर्वज्ञः भवेत्, सर्ववित् न भवेत् इति खलु। अस्तु, सर्वविशेषज्ञानवान् भवति। अत एव इदानीं तत्र लोके यद्यद् विद्यते तस्य सर्वस्य ज्ञानम् इति तथा योगसिद्धिप्रकरणे उच्यते खलु, तथा न इदं तादृशं न अत्र विवक्षितम्। नाम ब्रह्मज्ञानी नारिकेलवृक्षम् आरोढुं शक्नोति वा इति इत्यादि पृच्छति खलु, जनाः पृच्छन्ति तदेव। तथाविधं सर्वविज्ञानस्य विज्ञानम् अत्र प्राकरणिकं नास्ति। इदञ्च एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा इयं किमर्थं क्रियते इत्यादिकं परिशील्य खलु अर्थो वक्तव्यः। अतः योगविभूतयः यदा उच्यन्ते भुवनज्ञानं सूर्यसंयमात् इति सूत्रेण इत्यादिना उपायविशेषाः प्रदर्श्यन्ते विभूतिपादे योगशास्त्रे। तत्र उच्यमानं सर्वविज्ञानं तदपि सङ्कुचितमेव, परन्तु तद्वत् सर्वविज्ञानम् अत्र न विवक्षितं। तस्य अनपेक्षणात् प्रकरणानुपयुक्तत्वात् च न हि इदं योगसिद्धिप्रतिपादकं प्रकरणम्। अतः प्रकरणानुसारेण एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा उपपादनीया इति उपपादयिष्यते च। अग्रे एवं यथासम्भवं प्रतिवेदान्तं प्रतिज्ञादृष्टान्तौ प्रकृतित्वसाधनौ प्रत्येतव्यौ। यतः यत इतीयं पञ्चमी यतो वा इमानि भूतानि जायन्ते इत्यत्र जनिकर्तुः प्रकृतिः इति विशेषस्मरणात् प्रकृतिलक्षण एव अपादानि द्रष्टव्या। प्रकृतिलक्षणे एव अपादानि द्रष्टव्या। पञ्चमी वर्तते, यतो वा इमानि भूतानि जायन्ते। यतः इति पञ्चमी, सा च पञ्चमी जनिकर्तुप्रकृतिः इति सूत्रानुसारेण आगता। जायमानस्य जनिकर्तुः इत्युक्ते जायमानस्य इत्यर्थः। जनिक्रिया कर्तुः जायमानस्य उपादानं प्रकृतिः, प्रकृतिशब्दस्य उपादानमित्यर्थः। प्रकृतिशब्दः उपादाने प्रसिद्धः। तर्हि जायमानस्य यद् उपादानं तद् अपादानं स्यात् इति अपादानसंज्ञा विधीयते पाणिनिना। अपादाने पञ्चमी इत्यनेन पञ्चमी आगच्छति। घटो जायते, मृदः घटो जायते इत्यादौ जनिक्रियायाः कर्ता कः? मृदः घटो जायते इत्यत्र जनिक्रियायाः कर्ता कः? घटः, न तु कुलालः। कुलालस्तु जनयति क्रियायाः कर्ता, न तु जनिक्रियायाः। जनयति, कः जनयति? कुलालः जनयति। तद्बहूनां भ्रमो जायते तत्र। जनिक्रियायाः कर्ता कुलालः खलु इति, तथा न। जनयति इति क्रिया स एव खलु जनयति। अत्र जायते इति जनिक्रिया। कः जायते इति प्रश्नस्य उत्तरं किं? कुलालः इति न, घटः। तर्हि धात्वर्थव्यापार आश्रयत्वं कर्तृत्वम् इति उच्यमानरीत्या पारिभाषिकम् एवं तदेव। जनिक्रियाकर्ता घटः, तस्य यद् उपादानं मृत् तद् अपादानं स्यादिति उपादानस्य अपादानसंज्ञा विशिष्य विधीयते। सामान्यसूत्रेण न लभ्यते। उपादानवाचकशब्दस्य अपादानसंज्ञा इति शब्दस्य न अर्थस्य। कारकम् अर्थ एव, शब्दो न। शब्दस्य यो अर्थः तस्य अपादानसंज्ञायां तद्वाचकशब्दात् पञ्चमी भवति इति। एतत्तु ध्रुवमपाये अपादानमिति सूत्रेण न लभ्यते इति कृत्वा विशिष्य सूत्रम् आरब्धं। ध्रुवमपाये अपादानम् इत्युक्ते विश्लेषावधित्वम् अपेक्षते। विश्लेषं प्रति वृक्षात् पर्णं पतति इत्यत्र विश्लेषं प्रति अवधित्वम् अपेक्षते, तदा एव अपादानसंज्ञा भवति तेन सूत्रेण। तत्र अत्रापि अपादानसंज्ञा अपेक्षते। अत्र तु विश्लेषं विनापि कार्यक उपादान उपादेयोर्विश्लेषो नास्ति,
परन्तु मृदः घटो जायते इति प्रयोगो वर्तते मृदः इति पञ्चमी केन सूत्रेण इति पृष्टे अनेन सूत्रेण तद्वदेव अत्रापि यतो वा इमानि भूतानि जायन्ते यतः इति पञ्चमी नाम पञ्चम्यर्थे तसिल् प्रत्ययः यतः जनिकर्तुः प्रकृतिः अपादानसंज्ञकः एवं जनिकर्तुः या प्रकृतिः सा अपादानसंज्ञकः तद्वाचकशब्दात् पञ्चमी अनेन सूत्रेणापि अत्र आत्मनः प्रजा प्रजायन्ते इत्यादि सर्वत्र आत्मनः आकाशः सम्भूतः पञ्चमी आत्मनः पञ्चमी निमित्तत्वं तु अधिष्ठात्रन्तराभावादधिगन्तव्यम् यथा हि लोके मृत् निमित्तत्वं केन कथं ज्ञायते उपादानत्वं ज्ञातम् इत्युक्ते निमित्तत्वम् अर्थात् गम्यते तस्यैव इति तत् कथं गम्यते अन्यः नास्ति निमित्तं नाम किम् अधिष्ठाता अधिष्ठाता इत्यस्य वेदान्तरीत्या अधिष्ठानम् इत्यर्थो न अधिष्ठाता आत्मेन्द्रियाद्यधिष्ठाता अत्र कोऽर्थः आत्मा इन्द्रियाद्यधिष्ठाता नियन्ता इत्यर्थः बुद्धिपूर्वकः नियन्ता अधिष्ठाता इत्युच्यते बुद्धिपूर्वकं नियन्ता सः अत्र अधिष्ठाता इत्यनेन उच्यते तर्हि कुलालः यथा बुद्धिपूर्वकं नियमयति कारकव्यापारं तदा अत एव घटो जायते अन्यथा न जायते कारकव्यापारस्य बुद्धिपूर्वकं नियन्ता सः कः अत्र सृष्टेः पूर्वं विद्यते इत्युक्ते सदैव एकमेव अग्रे आसीत् इति एक एव पदार्थः सृष्टेः पूर्वं विद्यमानत्वेन श्राव्यते श्रुत्या तर्हि अन्यस्य तत्र श्रुत्य अप्रतिपाद्यत्वादेव यः अवशिष्टः वर्तते उपादानकारणं च भवति तस्यैव निमित्तकारणत्वं कल्पनीयम् इति लभ्यते सृष्टेः पूर्वं यः एकः अद्वितीयः विद्यते अन्यस्य अभावादेव यः विद्यते तस्यैव उपादानत्वं निमित्तत्वं च कल्पनीयम् अधिष्ठात्रन्तराभावः इत्युक्ते नियामकान्तराभावः एवं निमित्तकारणत्वेन बुद्धिपूर्वकारी कश्चित् कल्पयितुम् अन्यः न शक्यते तस्मात् परमात्मा एव स एव निमित्तत्वं तु अधिष्ठात्रन्तराभावात् अधिगन्तव्यं यथा हि लोके मृत् सुवर्णादिकम् उपादानकारणं कुलाल सुवर्णकारादीन् अधिष्ठातॄनपेक्ष्य प्रवर्तते एवं ब्रह्मणः उपादानकारणस्य सतः अन्यः अधिष्ठाता अपेक्ष्यः अस्ति ब्रह्म उपादानमिति भवता निर्णीतम् उपादानभूतस्य ब्रह्मणः कार्याकारेण परिणामं कर्तुं परिणमयितुं ब्रह्म परिणमयितुम् अन्यः कोऽपि अस्ति वा परिणमयितुम् इत्युक्ते विवर्तयितुम् अन्यः कोऽपि नास्ति अस्ति चेत् श्रुत्या उच्येत नोच्यते अन्यश्चेतनः सतः अन्यः अधिष्ठाता अपेक्ष्यः अस्ति नैवमस्ति प्रागुत्पत्तेः एकमेव अद्वितीयमित्यवधारणात् इति अवधारणं कृतम् एकमेव इति अधिष्ठात्रन्तराभावोऽपि प्रतिज्ञादृष्टान्त अनुपरोधादेव उदितः वेदितव्यः उक्तः वेदितव्यः अधिष्ठात्रन्तराभावः तदर्थ अधिष्ठात्रन्तराभावः इति कुत्र उक्तं सूत्रे इत्युक्ते प्रतिज्ञादृष्टान्तभ्यामेव इदमपि सूच्यते एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा यदि सङ्गमनीया तर्हि अधिष्ठात्रन्तरं न भवेत् यदि अधिष्ठाता अन्यः वर्तते इयं प्रतिज्ञा न उपपन्ना भवति किल तर्हि प्रतिज्ञादृष्टान्ताभ्यामेव निमित्तकारणमपि इदमेव इति लभ्यते उभयत्र सा एव युक्तिः यदि एतद्भिन्नम् अधिष्ठात्रन्तरं स्यात् तर्हि अस्य सर्वात्मकत्वं न स्यात् तावदेव परिच्छिन्नत्वमेव स्यात् अधिष्ठातरिह्युपादानादन्यस्मिन् अभ्युपगम्यमाने पुनरप्येकविज्ञानेन सर्वविज्ञानस्य असम्भवात् प्रतिज्ञादृष्टान्तोपरोध एव स्यात् तदेव उक्तं अधिष्ठातरिह्युपादानादन्यस्मिन् अभ्युपगम्यमाने अधिष्ठाता उपादानादन्यः इति अभ्युपगम्यते चेत् इति अधिष्ठातरी अभ्युपगम्यमाने कथम् उपादानादन्यत्वेन उपादानादन्यस्मिन् अधिष्ठातरि अभ्युपगम्यमाने पुनरप्येकविज्ञानेन सर्वविज्ञानस्य पुनरपि उपरोधः इत्यत्र अन्वयः एकविज्ञानेन सर्वविज्ञान असम्भवात् प्रतिज्ञादृष्टान्तोपरोधः पुनरपि स्यात्
तस्मात् अधिष्ठात्रन्तराभावात् आत्मनः कर्तृत्वम् उपादानान्तराभावात् च प्रकृतित्वम्। पुनः युक्त्यन्तरम् अग्रे सूत्रैः समुच्यते। कुतश्चात्मनि कर्तृत्वप्रकृतित्वे अभिध्योपदेशाच्च। अभिध्योपदेशश्च आत्मनः कर्तृत्वप्रकृतित्वे गमयति। सोकामयत बहुस्यां प्रजायेति तदैक्षत बहुस्यां प्रजायेय इति च। अभिध्योपदेशः इति पदमस्ति सूत्रे। अभिध्या नाम सृष्टिसङ्कल्पः। अभिध्यानं सृष्टिविषयकसङ्कल्पः, तस्य सर्वत्र श्रवणं वर्तते। सृष्टिविषयकसङ्कल्पं कृत्वा सृष्टवान् इति। अनेन किं भवति? सोकामयत बहुस्यां प्रजायेय तदैक्षत बहुस्यां प्रजायेय इति च। तत्र अभिध्यानपूर्विकायाः स्वातन्त्र्यप्रवृत्तेः कर्ता इति गम्यते। तत्र अभिध्योपदेशः सृष्टिविषयकसङ्कल्पप्रतिपादकानि वाक्यानि यदा परीक्ष्यन्ते तत्र द्वयमपि लभ्यते इति। कर्तृत्वमपि लभ्यते, उपादानत्वमपि लभ्यते। वाक्यानां रीतिः तथा वर्तते। कथमिति उच्यते? अभिध्यापूर्विकायाः स्वातन्त्र्यप्रवृत्तेः कर्ता इति गम्यते। अयं कर्ता, परमात्मा कर्ता इति गम्यते। कथं? स्वतन्त्रं प्रवर्तते, सः स्वयमेव सङ्कल्पं कृत्वा प्रवर्तते। यथा कुलालः घटनिर्माणे, तर्हि सः कर्ता इति तेन ज्ञायते। उपादानमिति कथं ज्ञायते इत्युक्ते बहु स्याम् इति प्रत्यगात्मविषयत्वात् बहुभवनाभिध्यानस्य अहमेव बहु स्याम् इति स्वात्मानमेव बहुधा दर्शयिष्यामि इत्येवं प्रकृतित्वमपि गम्यते, प्रकृतिरित्यपि गम्यते। यतः सृष्टिकारणीभूतम् अभिध्यानं स्वविषयकं दृश्यते। स्वविषयकेण अभिध्यानेन कुलालस्तु घटं कर्तुं किं विषयकम् अभिध्यानं करोति? मृद्विषयकम् अभिध्यानं करोति। उपादानविषयकम् अभिध्यानं खलु सः कुर्यात्। उपादानगोचर अपरोक्षज्ञानमेव तस्य अपेक्षते। अत्र तु सृष्टिप्रतिपादकवाक्येषु कथं वर्तते? स्वविषयकम् अभिध्यानं करोति इति वर्तते। एतद् अन्यथानुपपत्या स्वस्यैव उपादानत्वं कल्पनीयम्। यतः उपादानविषयकम् अभिध्यानमेव सृष्टौ उपयुज्यते। परमात्मा तु स्वविषयकम् अभिध्यानं करोति इति यदा उच्यते तदा सः स्वयमेव उपादानम् इति अनेन लभ्यते इति युक्तिः। अभिध्योपदेशाच्च नाम अभिध्यानाश्रयत्वात् अस्य कर्तृत्वं निमित्तत्वं गम्यते। तादृश अभिध्यानस्य स्वविषयकत्वात् उपादानत्वमपि अस्ति। समीचीनं। स्वविषयकत्वं कथं लब्धं? बहु स्याम्, अहमेव बहु स्याम् इति। तत्र अहमेव बहु स्याम् इत्यस्ति। अस्तु, तदेव भोः अभिध्यानस्य आकारः खलु प्रदर्शितः। अभिध्यानस्य कीदृशः आकारः? कथं सः अभिध्यानं कृतवान्? अहमेव बहु स्याम् इति। मृदं घटं करिष्यामि इतिवत् इदं कुलालस्य अभिध्यानं कीदृशम् इति पृष्टे कथं वक्तव्यं? तस्य आकारः इमां यद् मद्रूपमस्ति, मद्रूपं प्रपञ्चाकारेण परिणामं करोमि, परिणमयिष्यामि इति सङ्कल्पस्य आकारः। यथा मृदं घटं करिष्यामि इति कुलालस्य अभिध्यानं वक्तव्यं, तद्वदेव इदमपि उच्यते। साक्षात् चोभयाम्नानात् प्रकृतित्वस्य अयम् अभ्युच्चयः। इतश्च प्रकृतिर्ब्रह्म। प्रकृतित्वसमर्थने अयम् इयम् अभ्युच्चययुक्तिः। इतश्च प्रकृतिर्ब्रह्म यत्कारणं साक्षात् ब्रह्मैव कारणम् उपादाय प्रभवप्रलयौ आम्नायेते। सर्वाणि ह वा इमानि भूतानि आकाशादेव समुत्पद्यन्ते आकाशं प्रत्यस्तं यन्ति इति। उभयाम्नानम् इत्यस्ति किल सूत्रे। उभयाम्नानम् इत्यस्य सृष्टिप्रलययोराम्नानम् इत्यर्थः। न्यायरक्षामणिकारैः उभयाम्नानम् इत्यस्य किं निमित्तत्व उपादानत्वयोः आम्नानमिति योजितं।
साक्षादेव निमित्तत्व उपादानत्वयोः आम्नानं क्रियते इति तैः योजितं। भाष्यकारैः तथा नोक्तमस्ति। उभयाम्नानं नाम सृष्टिप्रलययोः आम्नानं। साक्षादेव ब्रह्मणि सकाशात् सृष्टिः तत्रैव लयः इति आम्नानमस्ति। सर्वाणि हवामानि इत्यादि। यद्धि यस्मात् प्रभवति यस्मिंश्च प्रलीयते तत् तस्य उपादानं प्रसिद्धम्। इदम् अपि युक्त्यन्तरं वर्तते। नाम केवलम् उपादानत्वं बोधयितुम् इदं सूत्रं प्रवृत्तम् इति भाष्यकारणमभिप्रायः। सर्व अभ्युच्चयुक्तिः खलु सा। तत्रापि तथैव साक्षादुभयाम्नानं नाम साक्षादेव वाचकेन शब्देन उभयाम्नानम् इति तैः योजितं। कारणत्वम् उपादानकारणत्वं च आम्नाय तदपि सम्यगेव। परस्परविरुद्धमिति न। सूत्राणां किं विश्वतममुखत्वात् तत्र अविरोधि सिद्धान्त अविरोधि अर्थवर्णने विरोधो नास्ति, दोषो नास्ति। यद्धि यस्मात् प्रभवति यस्मिंश्च प्रलीयते तत् तस्य उपादानं प्रसिद्धं। यथा व्रीहि यवादीनां पृथिवी नाम ततः एव जायते तस्मिन्नेव प्रलीयते। साक्षादिति च उपादानान्तरानुपादानं दर्शयत्याकाशादेवेति। उपादानान्तरद्वारा इति न इत्यभिप्रायः साक्षादित्यस्य। इदम् अवगन्तव्यम्। अत्र ब्रह्मणः उपादानत्वं घटं प्रति मृदः खलु उपादानत्वं। मृदः उपादानत्वं लोके प्रसिद्धं। तन्नास्ति इत्युच्यते वा वेदान्तसिद्धान्ते? उच्यते वा? नास्ति इति न वक्तुं शक्यते। यतः अन्वयव्यतिरेकसिद्धं तत्। अन्वयव्यतिरेकाभ्यां घटं प्रति मृदादेः उपादानत्वं घटादीन् प्रति मृदादीनाम् उपादानत्वं लोकसिद्धं न निराकर्तुं शक्यते। इदानीं भवता ब्रह्मणश्च उपादानत्वम् इत्युच्यते। तस्य का अपेक्षा? एकस्य एकम् उपादानं पर्याप्तं खलु? इत्युक्ते पर्याप्तं, परन्तु प्रमाणेन सिद्धं चेत् वारयितुं शक्यते वा? यथा एकस्य घटस्य एकः खलु कर्ता अपेक्षते, परन्तु पञ्चभिरयं घटः कृतः इति यदा प्रमाणसिद्धं तर्हि पञ्चानां कर्तृत्वं वारयितुं शक्यते वा? तथा नास्ति खलु। एक एव कुलालः पर्याप्तः एकस्य घटस्य इति कृत्वा भवन्तः कर्तारो न इति भो मया अस्माभिः पञ्चभिर्मिलित्वा कृतमिति यदा पञ्चापि पुरुषाः यदा प्रतिज्ञां कुर्वन्ति वयं के वारयितुम् इतिवत् एकस्य उपादानम् एकमेव पर्याप्तम् इति प्रसिद्धम्। एकमेव पर्याप्तं भवति सत्यं, परन्तु यदा श्रुतिस्तु तत्र ब्रह्मणोपि उपादानत्वं समर्थयति तर्हि इदम् अस्माभिः कर्तुं शक्यते। तत्र यथा लोकेपि पञ्चभिरयं घटः निर्मितः इत्युक्ते पञ्चकर्तारः यदा लभ्यन्ते तदा वयं किं कुर्मः? पञ्चानामपि भिन्नभिन्नव्यापारप्रयोजकत्वेन कर्तृत्वं वक्तव्यम्। एकमेव व्यापारं प्रयोजयन्ति इति न। भिन्नमेव कारकव्यापारं, कश्चित् दण्डव्यापारं पश्यति, कश्चित् चक्रव्यापारं पश्यति, एवं स्यात् खलु। मिलित्वा निर्मितम् इत्यत्र तथैव। एवं रीत्या पञ्चानां कर्तृत्वं यथा वयं व्यवस्थापयामः तथा मृदः यदुपादानत्वं तदपेक्षया किञ्चित् विलक्षणमेव ब्रह्मणः उपादानत्वं। ब्रह्मणः उपादानत्वं यदर्थं श्रुत्या उक्तं तत्तु मृदमादाय समर्थयितुं न शक्यते। मृदः उपादानत्वं यदर्थं लोकसिद्धं तत्तु ब्रह्म तत्स्थानीयं न। एवञ्च उभयोरपि उपादानत्वम् अविरोधेनैव लभ्यते। अत्र इदं वक्तव्यं ब्रह्मणः उपादानत्वं मृद्द्वारा इति न, साक्षादेव। मायाविषये तथा वयं वदामः। मायायाः घटं प्रति उपादानत्वम् अस्ति वा? परिणाम्योपादानत्वम् अस्ति। अस्माकं प्रक्रियारीत्या यदा उच्यते मायायाः उपादानत्वम् अस्ति, परिणाम्योपादानत्वम् इति। मायायाः घटं प्रति उपादानत्वं साक्षादस्ति वा? नास्ति। साक्षात् नास्ति। नास्ति, नापेक्षते। साक्षात् उपादानं भवतु न श्रुतिर्नास्ति तत्र। मायायाः उपादानत्वं कल्पितं। मायां तु प्रकृतिं विद्यात् इत्यादिकं वर्तते, नास्ति इति न, परन्तु मायायाः उपादानत्वं साक्षात् नापेक्ष्यते। यदि साक्षादेव अपेक्ष्यते तदा एव खलु तथा कल्पनीयं। माया किञ्चिदाकारेण पञ्चभूताद्याकारेण परिणमते। भूतानि पुनः भौतिकरूपेण पञ्चीकृतानि भवन्ति। भौतिकानां पुनः एवं क्रमेण आरम्भः।
आरम्भवादिनः परमाणुप्रक्रियाम् आरभ्य वदन्ति किल, तद्वदेव इदमपि योजनीयं। तर्हि माया मूलप्रकृतिः, साङ्ख्यानां शब्दमेव स्वीकृत्य वदामः, तत् स्वतन्त्रमिति साङ्ख्यैरुक्तं तन्मास्तु, अस्वतन्त्रा मूलप्रकृतिः माया इत्येव। मायायाः परम्परया एव घटादीन् प्रति उपादानत्वं। कदा यदा उपादानान्तरं साक्षात् अन्वयव्यतिरेकाभ्यां लभ्यते, यत्र तु उपादानान्तरं साक्षात् अन्वयव्यतिरेकाभ्यां न लभ्यते, लोकसिद्धं किमपि नास्ति, तत्र साक्षादेव मायायाः उपादानत्वं वदामः। यथा शुक्तिरूप्यपरिणामे रजताकारेण इदमवच्छिन्नचैतन्यगतस्य अज्ञानस्यैव परिणामः खलु। अज्ञानमित्युक्ते माया एव, माया कार्यं नास्ति अज्ञानं, तस्यैव अवस्थाविशेषः खलु अज्ञानं। तत्र किम् अज्ञानम् अन्यद्वारा अन्यत् किञ्चित् रूपान्तरं प्राप्य रजताकारेण परिणमते च नास्ति। यतः तत्र रजताकारेण परिणममानं वस्तुन्तरं नोपलभामहे इति कृत्वा तस्यैव साक्षात् परिणामः इति। एतत्तु प्रातिभासिकस्थले इत्येव न। यथा वयं तमः इति अतिरिक्तं पदार्थं कल्पयामः, तमः भावपदार्थं कल्पयामः खलु, तमसः भावत्वम् अङ्गीकृतं, भावत्वे अङ्गीकृते तमसः कथम् उत्पत्ति इति पृष्टे इदमपि विवरणकारीरुक्तं। साक्षात् मूलाज्ञानादेव उत्पत्तिर्भवतु, पञ्चभूतद्वारा इति वक्तव्यं भवतु। नाम पञ्चीकृत नाम तमोगुणोपेतैः पञ्चभूतैः तथा उच्यते वा? अत्र शुक्तिरूप्यपरिणामस्थले तथा उच्यते वा? तथा नोच्यते, परन्तु आकाशात् वायुः आयोरग्निः इति सृष्टिक्रमः उक्तः अस्ति। नापेक्षते इति भाति। तेन क्रमेण सृष्टिक्रमकाले पाञ्चभौतिक नापेक्षते। सृष्टिक्रमकाले पञ्चभूतादिक्रमेण येषाम् उत्पत्तिः तेषामेव आम्नानम्। अन्यथा तमसः यदि भावपदार्थत्वं स्यात्, सृष्टिश्च स्यात्, तर्हि सृष्टिप्रक्रियायां कुत्रापि तमसः उत्पत्तिर्न श्रुता खलु इति कश्चित् पृच्छेत्। उपनिषत्सु कुत्रापि तमः उत्पन्नम् इति नास्ति। इत्युक्ते तत्काले सृष्टिः खलु। क्रमेण प्रपञ्चसृष्टिः यदा वर्ण्यते तदानीं पञ्चभूतादिक्रमेण इत्यस्ति। तमसः सृष्टिस्तु तत्काले, यदा तमो दृश्यते तदा अव्यवहितपूर्वक्षणे सृष्टिः। एवं यदा पदार्थाः भवन्ति तेषां तु पञ्चभूतादिक्रमो नापेक्षते। परन्तु यद्यत् पाञ्चभौतिकत्वं नास्ति वा? नापेक्षते खलु, यद्यत् द्रव्यं तत्सर्वं पाञ्चभौतिकम् इति किमर्थं वक्तव्यं? तथा कः आग्रहः? तथा यथा शुक्तिरूप्यं तथा तमः वा? आम्, शुक्तिरूप्यं यथा तथैव तमः अपि। प्रक्रिया तथैव वक्तव्या। एतावता प्रातिभासिकत्वं भवति इति न, प्रातिभासिकत्वे व्यावहारिकत्वे च अन्यदेव नियामकं। तावदेव नियामकम् अन्यदेव। अविद्यातिरिक्तदोषजन्यत्वं नास्ति चेत् तमसः प्रातिभासिकत्वं न भवति। एवं च सा व्याप्तिर्नास्ति इत्येव। यद्यज्जन्यं तत् पाञ्चभौतिकम् इति व्याप्तिर्नास्ति। इदं सर्वं किमर्थम् आगतम् इदानीं? प्रसङ्गात् बहुदूरं गतम्। इदं वक्तुम् आरब्धं साक्षादेव इति। साक्षात् मायायाः परिणाम्योपादानत्वं साक्षात् मास्तु सर्वत्र। पञ्चभूतादिद्वारा यत्र परिणामः तत्र पञ्चभूतादिद्वारा एव। परन्तु आत्मनस्तु उपादानत्वं साक्षादेव वक्तव्यं। यतोहि इदं यदा पश्चात् प्रक्रियादृष्ट्या परिशोध्यते आत्मनः उपादानत्वं विवर्तकारणत्वं खलु वक्तव्यम्, अधिष्ठानत्वं खलु वक्तव्यं। तर्हि आत्मनः अधिष्ठानत्वम् अन्यद्वारा इति नास्ति, न वक्तुं शक्यते। आत्मा प्रथमं मृदं प्रति उपादानं भवति, इतः परं घटस्य मृदेव अधिष्ठानमिति वक्तुं शक्यते वा? न शक्यते। तर्हि अधिष्ठानत्वनिर्वाहकस्तु आत्मना स्वयमेव कर्तव्यः, स्वरूपेणैव अधिष्ठानत्वं निर्वोढव्यम् इति कृत्वा घटादीन् प्रति किञ्चित् अवच्छिन्नस्य उपादानत्वम् इत्यपि नास्ति। एवं खलु, सद्रूपेणैव उपादानम् आत्मनः विवर्तोपादानत्वं अधिष्ठानत्वापरपर्यायं विवर्तोपादानत्वम् आत्मनः यदस्ति तत् सद्रूपस्यैव तत्, किञ्चिदवच्छिन्नस्य अधिष्ठानत्वं नास्ति। रजतादीन् प्रति
चैतन्यस्य उपादानत्वं शुक्त्यवच्छिन्नस्यैव अत्र तु साक्षादेव तादृशस्थले अन्यद्वारा इति सर्वथा न शङ्क्यते इति यत्र किञ्चिदवच्छिन्नस्य उपादानत्वं तत्रापि तद्द्वारा नास्ति यथा शुक्त्यवच्छिन्नचैतन्यस्य रजतं प्रति विवर्तोपादानत्वं वक्तव्यं तत् शुक्तिद्वारा इति न शुक्तिद्वारा इत्युक्ते अन्यथा अर्थो भविष्यति शुक्त्यवच्छिन्नचैतन्यं शुक्तिं प्रत्येव साक्षात् उपादानं शुक्तिरेव रजतं प्रति उपादानमिति एतन्नास्ति यतः शुक्त्यवच्छिन्नचैतन्यस्य रजतं प्रति उपादानत्वम् अधिष्ठानत्वरूपं वक्तव्यं तत्र अधिष्ठानतां प्राप्तुम् आत्मनः एव सामर्थ्यमस्ति सत्यस्य किल अधिष्ठानत्वं वक्तव्यं न तु असत्यस्य एवञ्च शुक्तेः अधिष्ठानत्वम् इति न शुक्तेः अधिष्ठानत्वं सर्वथा नास्ति एव अधिष्ठानतावच्छेदकत्वमेव न तु अधिष्ठानत्वं सर्वथा नास्ति अधिष्ठानत्वम् अतः इदं पदार्थस्य वा शुक्तेर्वा अधिष्ठानत्वमिति नास्ति अधिष्ठानत्वं तदवच्छिन्नचैतन्यस्यैव तस्य चैतन्यस्य यत् उपादानत्वं विवर्तोपादानत्वं तत् साक्षादेव एवञ्च मायायां यः न्यायः सः अत्र नास्ति इति सम्यक् अवधारणीयं साक्षाच्च उभयां नाना साक्षादेव सृष्टिप्रलयकारणत्वेन उपादानत्वं वदति एवं घटादीनमपि मायावच्छिन्ने चैतन्ये अध्यासः चेदपि तत्र मायाद्वारा उपादानत्वम् इति नास्ति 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 साक्षात् चैतन्येव तथा उच्यते खलु मायावच्छिन्नचैतन्ये अध्यासः एवम् एवं तत् मायावच्छिन्नचैतन्ये इति उच्यते परन्तु अवच्छिन्नचैतन्ये इति तत्र अनवच्छिन्नचैतन्ये एव घटादेरध्यासात् अध्यासाङ्गीकारात् इति ग्रन्थेषु पङ्क्तिः लभ्यते अनवच्छिन्नचैतन्ये इत्यस्य अर्थः कः मायावच्छिन्नत्वं नास्ति इति न मायावच्छिन्नत्वं तु अस्ति मायाभिन्न परन्तु व्यावर्तकं किञ्चित् अवच्छेदकं नास्ति इत्यर्थः अवच्छिन्नचैतन्ये अध्यासः अनवच्छिन्नचैतन्ये अध्यासः इत्युक्ते माया किञ्चित् व्यावर्तकं भवति वा नास्ति अपरिच्छिन्ना वर्तते एवं माया किञ्चित् चैतन्यान्तरं व्यावर्तयितुं न इदमवच्छिन्नचैतन्ये अध्यासः इति किमर्थं वक्तव्यं शुक्त्यवच्छिन्नचैतन्ये इति घटावच्छिन्नचैतन्यस्य व्यावृत्यर्थम् एवं घटावच्छिन्नचैतन्यस्य रज्जुवच्छिन्नचैतन्ये सर्पाध्यासः शुक्त्यवच्छिन्नचैतन्ये रजताध्यासः तत्र रज्जुवच्छिन्नचैतन्यव्यावर्तनाय शुक्त्यवच्छिन्नचैतन्यमिति वदामः एवं तत्र अत्र नास्ति मायावच्छिन्नचैतन्यमिति तथा नास्ति विशेषणं न इति उपलक्षणम् आम् तदुपलक्षणम् उभयत्रापि तथैव शुक्त्यवच्छिन्नचैतन्ये इत्यत्रापि शुक्तिः विशेषणं न शुक्तिः यदि विशेषणं स्यात् तर्हि शुक्तिविशिष्टचैतन्ये अध्यासः इति भविष्यति तर्हि शुक्तेरपि अधिष्ठानत्वं भवति शुक्तेरधिष्ठानत्वं न विवक्षितं केवलं व्यावर्तकमेव उपलक्षणमेव तत्रापि उपाधिः इति उच्यताम् उपलक्षणमिति मास्तु उपाधिः विद्यमानं सद्व्यावर्तकम् इत्येव शुक्त्युपहिते चैतन्ये इति तस्य निष्कृष्टार्थः साक्षादिति च उपादानान्तरानुपादानं दर्शयति आकाशादेव इति उपादानान्तर अनुपादानम् अत्र अनुपादानं नाम अग्रहणम् उपादानान्तरं न गृह्यते साक्षादेव उपादानं साक्षादेव आत्मनः सकाशात् सृष्टिं श्रावयति साक्षादेव श्रावयति इत्युक्ते तर्हि माया किमर्थम् आनीयते भवता इत्युक्ते तत् प्रक्रियानिर्वाहार्थं साक्षादेव शुद्धस्य परमात्मनः निर्गुणस्य कथं वेदादिप्रपञ्चं प्रति उपादानत्वम् इत्यपेक्षायां निर्गुणस्य परमात्मन एव उपादानत्वं वक्तव्यं परन्तु मायावच्छेदेन इति वक्तव्यं निर्गुणस्य इत्युक्ते तावता मायावच्छेदेन इति कथनमात्रेण निर्गुणत्वं भग्नमिति न ब्रह्मणः अथवा चैतन्यस्य मायावच्छेदेनैव उपादानत्वं सम्यक् आगतं तावदेव माया अनवच्छिन्नस्य उपादानत्वं नास्ति मायावच्छेदं विना उपादानत्वं नास्ति तर्हि श्रुत्या श्रुतस्य उपादानत्वस्य साक्षादुपादानत्वस्य निर्वाहाय तत्र मायावच्छेदः कल्पितः तावदेव एतावता मायावच्छेदे प्रकल्पिते साक्षादुपादानत्वं गतम् इति न साक्षादुपादानत्वम् उपपादनीयमित्येतदर्थमेव मायावच्छिन्नत्वं कल्पितम्
मायावच्छिन्नत्वमपि न श्रुतम् एवं तत् सदैव सौम्येदमग्र आसीत् इत्येव उक्तं माया आसीदेव एवमेव मायायाः अनादित्वं नास्ति वा मायायाः अनादित्वं वक्तव्यम् अनादिभूता मायापि आसीत् परन्तु श्रुत्या तन्न वक्तव्यं श्रुतिस्तु पारमार्थिकम् एकमेव सत्यम् इति बोधयितुम् उपक्रमं करोति पारमार्थिकसत्यत्वं तस्याः नास्ति किल श्रुत्या मायापि आसीत् इत्युक्ते मायायाः पारमार्थिकसत्यत्वम् इत्येव अस्माभिः ग्राह्यं स्यात् अतः श्रुत्या न वक्तव्यं श्रुतिस्तु उपक्रमोपसंहाराभ्याम् एकमेव अद्वितीयम् इति उपपादयितुं यतमाना वर्तते अतः सदैव सौम्येदमग्र आसीत् एकमेव अद्वितीयं परमार्थसत्यम् अन्यन्नास्ति माया तु आसीत् सा अपरमार्थभूता आसीत् अनादिभूता आसीत् तदवच्छेदेनैव अस्य उपादानत्वं वक्तव्यम् उच्यमानं च उपादानत्वं साक्षादेव आम् इति विवक्षा प्रत्यस्तमयश्च न उपादानाद् अन्यत्र कार्यस्य दृष्टि प्रत्यस्तयन्ति इति अस्ति खलु प्रत्यस्तमयश्च इति अस्ति वा एवं न उपादानाद् अन्यत्र कार्यस्य दृष्टः प्रत्यस्तमयः एवं विलयः एवम् अतः मम तत्रैव लयः प्रतिपादितः तस्माद् उपादानात् अग्रे आत्मकृतेः परिणामात् इतश्च प्रकृतिर्ब्रह्म यत्कारणं ब्रह्मप्रक्रियायां तदात्मानं स्वयमकुरुत तदात्मानं स्वयमकुरुत तदात्मानग् स्वयमकुरुत इत्यात्मनः कर्मत्वं कर्तृत्वं च दर्शयति आत्मानमिति कर्मत्वं स्वयमकुरुत इति कर्तृत्वम् एवं कथं पुनः पूर्वसिद्धस्य अत्र आत्मकृतेः परिणामादित्यत्र एवमेव अन्वयो नास्ति आत्मकृतेः परिणामात् आत्मकृतेः परिणामादिति अन्वयो न आत्मकृतेः इति एकः अंशः परिणामादित्यपरः अंशः आत्मकृतेः स्वविषयककृतेः पूर्वोक्ता युक्तिरेव प्रकारान्तरेण उच्यते पूर्वं स्वविषयक अभिध्यानम् उक्तम् इदानीं स्वविषयककृतिरुच्यते न केवलं स्वविषयकम् अभिध्यानं स्वयम् अकुरुत इति स्वविषयककृतिरप्यस्ति इति युक्त्यन्तरम् आत्मकृतेः आत्मविषयककृतेः तदात्मानं स्वयमकुरुत आत्मविषयककृतिः इति आत्मनः कर्मत्वं कर्तृत्वं च दर्शयति कः अकुरुत स एव परन्तु इदं विरुद्धं खलु किं विरुद्धं कर्तृकर्मभावः एकत्र भवितुं नार्हति रूपान्तरेण वक्तव्यम् उच्यमानं किमिति प्रथमतः श्रोतव्यं खलु अनन्तरं तत् प्रकारान्तरेण उपपादनीयम् इदानीम् एवम् उच्यमानं शृणुमः तद् आत्मानं स्वयम् अकुरुत इत्यस्ति वाक्यम् आत्मानमेव कृत्या विषयीकरोति कर्मकर्तृविरोधस्तु रूपान्तरप्रकल्पनेन परिह्रियताम् परन्तु एतादृशी युक्तिः किमर्थं श्रुते इत्युक्ते अन्यद् उपादानं नास्ति इति अन्यदुपादानं नास्ति इति दर्शयितुमेव एवञ्च यथा आत्मविषयकम् अभिध्यानम् उक्तं तद्वदेव अत्र आत्मविषयककृतिरुच्यते कर्तृत्वमपि तस्यैव स एव अकुरुत इति आत्मानमेव स्वयम् अकुरुत इति स्वयम् इति किमर्थं कर्तृन्तरव्यवच्छेदाय आत्मानम् अकुरुत अन्यः कोऽपि अकुरुत इति न स्वयमेव अकुरुत इति स्वयं पदेन आत्मानम् इति पदेन च उपादानत्वं कर्तृत्वं च सूच्यते कर्मकर्तृविरोधः कथं परिहरणीयः अन्यत् द्वारकारणं कथं परिहरणीयः कर्मकर्तृविरोधः वस्तुगत्या रूपभेदेन इत्येव किं रूपभेदं प्रकल्प्य इत्युक्ते रूपभेदः यदि कल्प्यते तर्हि भिन्नरूपेण उपादानत्वं निमित्तत्वं च स्यात् अस्तु कोऽपि विरोधो नास्ति भिन्ननिमित्तोपादानत्वं एकस्यैव वस्तुनः अपेक्षते खलु रूपभेदेन अस्तु एकस्यैव तथा नाभिप्रेतं खलु किमर्थम् एकरूपेणैव तस्य उपादानत्वं निमित्तत्वं च उक्तं रूपभेदः नाम कियान् भवति अत्र तादृश अभिध्यानादि आश्रयत्वेन कर्तृत्वं तद्विषयत्वेन उपादानत्वम् अन्यत् किमपि रूपभेदः नापेक्षते तावानेव तदाश्रयत्वेन कर्तृत्वं
तद्विषयत्वेन उपादानत्वम् इत्येव। आत्मानमिति कर्मत्वं स्वयमकुरुत इति कर्तृत्वं कथं पुनः पूर्वसिद्धस्य सतः कर्तृत्वेन व्यवस्थितस्य क्रियमाणत्वं शक्तिं सम्पादयितुं पूर्वसिद्धस्य सतः खलु कर्तृत्वम् एवं कर्तृत्वं वर्तते इत्युक्ते पूर्वसिद्धत्वम् अपेक्षते। पूर्वं सः सज्जो वर्तते, तदा एव कर्ता। पूर्वसिद्धस्य सतः कर्तृत्वेन व्यवस्थितस्य क्रियमाणत्वं कथं शक्यं सम्पादयितुं? सः क्रियमाणः, सः कृतिविषयः इत्युक्ते कृतिविषयस्तु साध्यः खलु। यः कृतिविषयः सः साध्यः, यः कर्ता सः सिद्धः। एवं प्रकारान्तरेण विरोधं शङ्कते। परिणामादिति ब्रूमः। तस्य प्रश्नस्य समाधानम् उच्यते परिणामादिति सूत्रे द्वितीयांशेन। एवञ्च आत्मकृतेः परिणामादिति एकवाक्यता नास्ति, पदैकवाक्यता नास्ति। आत्मकृतेः इति भिन्नं वाक्यं, परिणामादिति भिन्नं वाक्यं। आत्मकृतेः इत्यनेन किं बोध्यते? अभिन्ननिमित्तोपादान तस्मादभिन्ननिमित्तोपादानत्वमेव इति हेतुत्वार्थकपञ्चमी। ततः परं शङ्कानिराकरणपरिणामः। पूर्वसिद्धोऽपि हि सन् आत्मा विशेषेण विकारात्मना परिणमयामास आत्मानम् इति। परिणमयामास आत्मानम् इति। तर्हि विकारात्मना तस्य साध्यत्वं, कृतिसाध्यत्वं पूर्वम् असिद्धस्य खलु कृतिसाध्यत्वं वक्तव्यं। कृतिविषयत्वं तु कृतिसाध्यत्वं वक्तव्यं। तर्हि केन रूपेण साध्यत्वम् इत्युक्ते रूपान्तरेण वेदादिप्रपञ्चाकारेण साध्यत्वं, स्वरूपेण सिद्धत्वं। अभिध्यानसङ्कल्पादि आश्रयत्वेन सिद्धः सः कर्ता भवति। प्रपञ्चात्मना रूपान्तरं प्राप्नुवन् सः कृतिसाध्यो भवति रूपभेदेन इत्यपि तत्रापि तथैव। पूर्वसिद्धोऽपि हि सन् आत्मा विशेषेण विकारात्मना परिणमयामास आत्मानम्। विकारात्मना परिणामो मृदाद्यासु प्रकृतिषु उपलब्धः। स्वयमिति च विशेषणान् निमित्तान्तरानपेक्षत्वमपि प्रतीयते। कथं रूपभेदः इदानीं कथं वक्तव्यः? विकार उक्तं खलु, तद् आश्रयत्वेन कर्तृत्वं सिद्धत्वं च। सिद्धत्वं कर्तृत्वम् एतद्वयम् अभिध्यानादि आश्रयत्वेन। अभिध्यानं मायापरिणामः, तदाश्रयत्वेन। अभिध्यानमिति कश्चित् मायापरिणामविशेषः खलु, तदाश्रयत्वेन कर्तृत्वं। कर्मत्वं वेदाकारेण परिणममानत्वेन कर्मत्वम्। इदम् एकत्र कथं भवति विरुद्धं खलु इति चेत् श्रुत्या उक्तम् इति कृत्वा स्वीक्रियते। न एकत्र एवम् अन्यत्र न दृष्टम्, इदम् अन्यस्य न दृष्टं लोके। परन्तु वेदाद्याकारेण परिणममानत्वं तदनुकूलकृत्याश्रयत्वं च एकत्र विरुद्धं खलु इति चेत् श्रुत्युक्तत्वं तथैव उच्यते। तथा उच्यमानं तु रूपभेदेन परिह्रियते। विरुद्धम् इति कोऽर्थः? एकस्य उपादानत्वं निमित्तत्वं च लोके न दृष्टं तावदेव। रूपभेदेन न वक्तुं शक्यते इति नास्ति, न दृष्टं लोके। तदपि क्वचित् नैयायिकप्रक्रियानुसारेण उपपादयितुं शक्यते इत्यपि सिद्धिकाराः वदन्ति। परन्तु सामान्यतः तत्र लोके न दृष्टं। न मास्तु, दृष्टान्तमादाय इदं वक्तव्यमिति नास्ति। अनुमानेन किमपि साधनीयं चेदेव खलु कुत्र दृष्टम् इति प्रश्नः। कुत्रापि न दृष्टं चेदपि किमर्थं क्लेशः? कुतः क्लेशः? श्रुत्युक्तं स्वीकर्तव्यं। दृष्टान्तानुसारेण तु कल्पनं चेत् अनुमाने तथा। विकारात्मना परिणामो मृदाद्यासु प्रकृतिषु उपलब्धः। स्वयमिति च विशेषणान् निमित्तान्तर अनपेक्षत्वमपि प्रतीयते। परिणामादिति वा पृथक् सूत्रम्। तस्य आश्रयत्वेन तदाश्रयत्वेन कर्तृत्वं विषयत्वेन उपादानत्वम् इत्युक्तं। नाम आश्रयत्वमेव कर्तृत्वम्, आश्रयत्वेन कर्तृत्वं च कः? आश्रयत्वमेव कर्तृत्वम् इति भवतु। आश्रयत्वेन कर्तृत्वम् इति विरोधो नास्ति। निमित्तकारणता अवच्छेदधर्मः आश्रयत्वम्। उपादानकारणता अवच्छेदधर्मः वेदाद्याकारेण परिणामः। इदानीम् उभयोः सामानाधिकरण्यं नागतम्। यदा आश्रयत्वमस्ति तदा कर्तृत्वमपि नाम विषयत्वमपि अस्ति। सामानाधिकरण्यं न ऐक्यमागतम् इति पृच्छति। एवं खलु? एवं
समानाधिकरण नाम कर्मकर्तृविरोधः कर्मत्वं कर्तृत्वं यदि समानाधिकरणं स्यात् तर्हि कर्मकर्तृविरोधः इत्येव खलु। एतेषां धर्माणां परस्परं इदं कृत्वापि वक्तुं शक्यते। नाम कर्तृत्वं उपादानगोचर ज्ञानवत्वेन कर्तृत्वं कृतिमत्वेन तथा न वक्तव्यम्। ऐक्यमागतं वा? ऐक्ये सत्यपि रूपभेदः अस्ति खलु। किं कः रूपभेदः? ऐक्यमागतम् इत्यस्य कः आशयः? कर्तृत्वं नाम कश्चित् अखण्डोपाधिर्नास्ति खलु। कर्तृत्वं नाम उपादानगोचर कृत्याश्रयत्वमेव कर्तृत्वम्। उपादानविषयकज्ञानाश्रयत्वमेव कर्तृत्वम्। अखण्डोपाधिरूपं कर्तृत्वं स्वीकर्तव्यं तावदेव। सखण्डोपाधिः तत्र नियामको भवति। अखण्डं कर्तृत्वं सखण्डेन धर्मेण अवच्छिद्यते, समानाधिकरणेन धर्मेण। तथा वक्तुं शक्यते, क्लेशो नास्ति। अखण्डमेव कर्तृत्वमस्तु, एतद् लोकसिद्धं नास्ति किल इदम् एतादृशम्। अथवा तत्र समानाधिकरणम् अन्यं धर्मम् अवच्छेदकं कुर्मः, तदानीमपि क्लेशो नास्ति। कर्तृत्वं ज्ञानवत्वं कृतिमत्वम् इति धर्मद्वयमस्ति। अनयोः परस्परं कृतिमत्वरूपं कर्तृत्वं यदा उच्यते, ज्ञानवत्वं तत्र ज्ञानवत्वेन रूपेण कृतिमत्वरूपं कर्तृत्वं कृतिमति ज्ञानवत्वमस्ति। चिन्तयामः, पश्यामि तत्र केनचित् रूपान्तरेण वक्तव्यं तावदेव। धर्मिणः कर्तृत्वं वक्तव्यं। कर्तृत्वम् इत्यस्य स्वरूपं अखण्डं क्रियते चेत् सखण्डः सः धर्मः अवच्छेदकः कल्पयितुं शक्यते। तथैव वक्तव्यमिति भाति। परिणामादिति वा पृथक् सूत्रं तस्य एषः अर्थः। इतश्च प्रकृतिर्ब्रह्म यत्कारणं ब्रह्मण एव विकारात्मना परिणामः सामानाधिकरण्येन अन्नायते सच्च त्यच्च अभवत् निरुक्तं च अनिरुक्तं च इत्यादिना इति। इदानीं पूर्वं कथं व्याख्यातम्? आत्मकृतेः इत्येकम् अंशं व्याख्याय तदुपरि एकं प्रश्नं कृत्वा तस्य समाधानं वक्तुं परिणामादिति अवतारणं कृतम्। इदानीं प्रकारान्तरेण व्याख्यानं यदा क्रियते इदं सूत्रान्तरम् इत्युच्यते। तर्हि एतावत्पर्यन्तं यत् चिन्तितं सर्वम् आत्मकृतेः इत्यस्यैव समाधानमिति, नाम तस्यैव व्याख्यानमिति गन्तव्यं, परित्यक्तव्यम्। इत्युक्ते आत्मकृतेः इति सूत्रस्य इत्यस्य अंशस्य अर्थविवरणे कृते यत् चोद्यम् आगच्छति तस्य उत्तरमपि तस्यैव सूत्रस्य विषयः, तस्यैव सूत्रस्य विषयः इति। परिणामादिति पृथक् क्रियते, सूत्रान्तरमिति क्रियते। परिणामादिति वा सूत्र पृथक् सूत्रं तस्य पृथक्त्वेन कल्पितस्य इदानीं पृथक् एषः अर्थः। इतश्च प्रकृतिर्ब्रह्म यत्कारणं ब्रह्मण एव विकारात्मना अयं परिणामः सामानाधिकरण्येन आम्नायते सच्च त्यच्चा भवति। नूतनं पूर्वापेक्षया विलक्षणा युक्तिः वक्तुं शक्यते। सामानाधिकरण्येन आम्नायते इति सच्च त्यच्चा भवति निरुक्तं च अनिरुक्तं च। ब्रह्म सच्च अभवत् त्यच्च अभवत्, ब्रह्मैव अभवत्, सामानाधिकरणेन निर्देशः। इयमपि युक्तिः तत्र सङ्ग्रहीतुं शक्यते इति, तदर्थं पृथक् सूत्रत्वं कल्पितम्। आत्मविषयककृतिः अत्र नोच्यते। सच्च त्यच्च अभवत् इत्युच्यते। सत् त्यत् इति मूर्तामूर्तभेदेन ब्रह्मैव अभवत्, मृदेव घटः अभूत्। सामानाधिकरणेन निर्देशस्तु उपादानोपादेयभावस्थले एव दृश्यते। कुलालो घटः इति न दृश्यते, मृद्घटः इत्यादिरेव दृश्यते। अत्र सत् त्यच्च अभवत्, कः अभवत्? ब्रह्मैव। ब्रह्म सच्च त्यच्च अभवत्। अनेन सामानाधिकरणेन निर्देशोऽपि उपादान उपादेय भावे तात्पर्यग्राहकः इति युक्त्यन्तरसमुच्चयाय अस्तु पृथक् सूत्रम् इति। इयं युक्तिः अवश्यं योजनीया, समुच्चेतव्या अस्ति। कोऽपि चशब्दः नास्ति तत्र।
तर्हि सूत्रमेव एकम् अंशं पृथक् कृत्य एवं व्याख्यास्यामः परिणामः इति कुर्मः इति प्रकारान्तरेण व्याख्यानम्। अत्र अयमेकः अंशः वक्तव्यः। परिणामादिति सूत्रे अस्ति, विवर्तादिति खलु वक्तव्यं। परिणामः नाङ्गीक्रियते ब्रह्मणः इति परिणामादिति किमर्थम् उक्तं? प्राचीनकाले परिणाम एव स्वीकृतः, पश्चादेव विवर्तवादः, एवं वक्तुं न शक्यते। आधुनिकानां किमपि कल्पनं भ्रमः बहुधा जायते। एवं किमपि नास्ति। परिणामशब्दः विवर्तशब्दश्च इदानीं यथा अस्माभिः परिभाषया प्रयुज्यते द्वौ शब्दौ, तथा विभागेन व्यवहारः पूर्वं नासीत् तावदेव। परिणामशब्दस्य विवर्तशब्दस्य च वाच्यार्थः एक एव, अवस्थान्तरप्राप्तिः इत्येव। तत्तु पश्चात् ग्रन्थेषु व्यवहारनियमः कृतः। यथा असत् शब्दः मिथ्याशब्दश्च परिष्कृतग्रन्थेषु निष्कृष्टकृतः खलु। असदिति निरात्मकं वस्तु उच्यते, निरात्मकम् उच्यते। मिथ्या इति शब्देन असत् नोच्यते। असदिति षष्शृङ्गादिकम् मिथ्याशब्देन तन्न व्यवह्रियते इति। आकरग्रन्थेषु पश्यन्तु, असदिति मिथ्या इति पर्यायत्वेन असत्पदं प्रयुज्यते। सद्भिन्नं तावदेव। असदिति शब्दस्य वाच्यार्थः सद्भिन्नं तावदेव असत्। मिथ्या इत्यर्थे असत्पदं न प्रयोक्तव्यमिति नास्ति। आकरग्रन्थेषु तथैव प्रयुज्यते। अतः परिष्कृतग्रन्थेषु प्रक्रियाग्रन्थेषु यदा शब्दविशेषः परिभाषया अर्थविशेषे परिभाषया व्यवस्थाप्यते, तां व्यवस्थां दृष्ट्वा आकरग्रन्थस्य व्याख्यानं न कर्तव्यम् इत्येव। एवञ्च अत्र परिणामः इत्युक्ते अवस्थान्तरप्राप्तिः इत्येव विवक्षितं। तत् समसत्ताक अवस्थान्तरप्राप्तिर्वा विषमसत्ताक अवस्थान्तरप्राप्तिर्वा इत्युक्ते अन्यदेतत्। तद्विषये इदानीं चिन्तनं न आरब्धमस्ति। ब्रह्मणस्तु अवस्थान्तरमेव प्रपञ्चः इत्येतावत्पर्यन्तमेव सूत्रकारेण एतावता व्युत्पादितं। यदि ब्रह्मणः अवस्थान्तरं भवति तर्हि स्वरूपप्रच्युतिर्भवेन्न वा इति तर्कम् उत्थाप्य तस्य परिहारादिकं कर्तुं द्वितीयाध्याये अधिकरणम् आगमिष्यति। अत्र विवर्तत्वमेव स्वरूपप्रच्युतिं विनैव अयं परिणामः इत्युक्ते विवर्तः इति। स्वरूपप्रच्युतिं विना यः परिणामः तस्य सः परिणामः विवर्तशब्देन व्यवहर्तव्यः इति तु प्राचीनकाले व्यवस्था नास्ति तावदेव। शब्दव्यवहारव्यवस्था नागता। परिणामः इत्युक्ते अवस्थान्तरप्राप्तिः तावदेव। तावदेव। तत् स्वरूपप्रच्युतिं विनैव इति व्यवस्थापयितुं कृत्सप्रसक्तिर्निरवयवत्वशब्दकोपो वा अधिकरणम् आगमिष्यति। एतावता सूत्रकारेण सा चर्चा न प्रस्तुता। योनिश्च हि गीयते। इतश्च प्रकृतिर्ब्रह्म यत्कारणं ब्रह्म योनिरित्यपि पठ्यते वेदान्तेषु कर्तारमीशं पुरुषं ब्रह्मयोनिम् इति। यत् भूतयोनिं परिपश्यन्ति धीराः इति च। योनिशब्दश्च प्रकृतिवचनः समधिगतः लोके पृथिवीयोनिरोषधिवनस्पतीनाम् इति। स्त्रीयोनिरप्यस्ति अस्त्येव अवयवद्वारेण गर्भं प्रत्युपादानकारणं। तत्रापि योनिशब्दव्यवहारस्तु तथैव इति। गर्भं प्रति उपादानत्वादेव एवञ्च योनिशब्दस्तु उपादाने प्रसिद्धः इति जातम्। क्वचित् स्थानवचनोऽपि योनिशब्दो दृष्टः। यद्यपि दृष्टः क्वचित् तु स्थानपर्यायतयापि योनिशब्दः यद्यपि दृष्टः। योनिष्ट इन्द्र निषदे अकारि इति। हे इन्द्र ते योनिः, योनिष्टे इन्द्र, हे इन्द्र ते योनिः इत्यस्ति। ते स्थानं, तव स्थानम् इत्यर्थः। योनिः ते, योनिष्टे, योनिष्ट आयाति। वाक्यशेषात् तु अत्र प्रकृतिवचनता परिगृह्यते, यथा ऊर्णनाभिसृजते गृह्णते च। एवञ्च यद्यपि स्थानवचनोऽपि योनिशब्दः अस्ति, परन्तु तर्हि वाक्यशेषेण निर्णयः कर्तव्यः प्रकृते कः अर्थो ग्राह्यः इति। अत्र तु उपादानम् इत्यर्थे एव प्रयोगः। उभयत्रापि शक्तिरस्ति। ब्रह्मयोनिम् इति उपादानवर्तया एव प्रयुज्यते। एवं ब्रह्मस्थानकम् इति अर्थविवक्षायां प्रयोजनं नास्ति। दृष्टान्तोऽपि तथैव यथोर्णनाभिसृजते गृह्णते च इत्येवं जातीयकात्। तदेवं प्रकृतित्वं ब्रह्मणः प्रसिद्धम्।
यत् पुनरिदमुक्तम् ईक्षापूर्वकं कर्तृत्वं निमित्तकारणेष्वेव कुलालादिषु लोके दृष्टं न उपादानेषु इत्यादि तत् प्रत्युच्यते न लोकवदिह भवितव्यम् लोके निमित्तमन्यत उपादानमन्यत इति खलु दृष्टं चेतनस्य उपादानत्वम् अचेतनस्य चेतनस्य निमित्तत्वम् अचेतनस्यैव उपादानत्वम् इति कर्तृत्वरूपं निमित्तत्वं चेतनस्य इति अयं नियमः लोके दृश्यते भवता तु एकस्यैव चेतनस्य निमित्तत्वम् उपादानत्वं च उच्यते चेत् कथं लोकविरोधो भवति इति शङ्कायां तत् प्रत्युच्यते नाम चेतनस्य निमित्तत्वमेव इति लोके नियमः ब्रह्मणः अपि चेतनत्वात् तस्य निमित्तत्वं चेतनस्य द्रव्यं प्रति निमित्तत्वमेव उपादानत्वं न भवति न लोकवदिह भवितव्यं न ह्यनुमानम् अनुमानगम्योऽर्थः न ह्ययम् अनुमानगम्योऽर्थः मया उक्तमेव अनुमानेन कल्पनं क्रियते चेत् लोके कुत्र दृष्टम् इति व्याप्तिग्रहणभूमिः प्रदर्शनीया दृष्टान्तः यदि इदम् अनुमानेन कल्प्यते तर्हि लोकवत् यथा दृष्टं कल्पनीयम् अनुमानेन न कल्प्यते चेत् यथा श्रुति कल्पनीयं तदानीं श्रुतेस्तात्पर्यलिङ्गान्येव पर्यालोचनीयानि तात्पर्यलिङ्गैः यः अर्थः श्रुतिवाक्यात् प्रतीयते सः स्वीकर्तव्यः इत्येव लोके कथं दृष्टमिति न शब्दगम्यत्वात् तस्य अर्थस्य यथा शब्दमिह उपपत्तिरस्ति वा उपपत्तिरस्ति लोके न दृष्टमित्युक्ते लोकविरुद्धमिति न लोके न दृष्टं तावदेव लोकविरोधः अन्यः का उपपत्तिरस्ति तच्च अग्रे वक्ष्यते उपपत्तिविचाराय एव अग्रिम अध्यायः आरभ्यते अत एव इदानीम् उपपत्तिविचारो न कर्तव्यः नाम का उपपत्तिर्वक्ष्यते इति भवता स्वयमेव ज्ञातुं शक्यते वयं प्रक्रियाग्रन्थान् पठामः विवर्तोपादानत्वं वक्तव्यम् अधिष्ठानत्वं वक्तव्यं विरोधपरिहाराय क्लेशो नास्ति परन्तु सूत्र अधिकरणक्रमेण सह विचारः नागतः सूत्रकारः क्रमेण गच्छन्नस्ति अस्माभिः यद्यत् ज्ञातं केवलं श्रुत्या एकः अर्थः कल्प्यते चेत् तत् समीचीनं न भवति उपपत्तिस्तु तात्पर्यलिङ्गविधया अपेक्ष्यते तात्पर्यलिङ्गविधया अपेक्षिता उपपत्तिरन्या दृष्टान्तः अन्यः कश्चित् दृष्टान्तो नास्ति इति कृत्वा उपपत्तिर्नास्ति इति न उपपत्तिर्नास्ति इति कदा आयाति श्रुत्या यद् उच्यते तत् मानान्तरविरुद्धं चेदायाति अस्मिन् अर्थे एवं न दृश्यते इति एतावता पश्यन्तु तत्र लोकान्तरं नास्ति इति कश्चित् वदति नास्तिकः वदति कुतः लोकान्तरं न दृश्यते लोकान्तरं गत्वा कोऽपि न आगत्य न उक्तवान् एतेन लोकान्तरं नास्ति इत्यायाति वा न दृष्टं तावदेव अयं दृष्टान्तो नास्ति इत्येव लोकान्तरमस्ति इति दृष्टान्तेन कल्पितं चेत् कुत्र दृष्टम् एवं लोकान्तरगमनं प्रत्यक्षतः अवगतं वा अनुमानेन एवं नास्ति प्रत्यक्षेण तथा न दृष्टं तावदेव एवमेव अभिन्ननिमित्तोपादानभूतं वस्तुन्तरं लोके न दृश्यते इति तावता इदं न भवति श्रुत्या उक्तं न भवति अनुपपन्नम् इति वक्तुं न शक्यते इति तावदेव अभिन्न उपादाननिमित्तयोः एकत्र उपादानत्वं निमित्तत्वं च एकत्र वक्तुम् एकं स्थलं न दृश्यते तावता तत्र श्रुत्या तथा न वक्तव्यमिति नास्ति तर्हि कुत्र उपपत्तिः तत्र तदेव उच्यते लोके किमर्थं तथा न दृश्यते चेतनस्य उपादानत्वं द्रव्यं प्रति उपादानत्वं न भवितुमर्हति तस्मादेव तथा न दृश्यते इदानीम् उपपत्तिविरोधः चेतनस्य कथं द्रव्यं प्रत्युपादानत्वं लोके न दृश्यते इत्येतावन्मात्रं नास्ति भोः सः उपरि पृच्छेत् लोके न दृश्यते इत्येतावता वयम् उपपत्तिविरोधं न पृच्छामः लोके किमर्थं न दृश्यते इत्युक्ते द्रव्यं प्रति चेतनस्य उपादानत्वं न घटते चेतनस्य निरवयवत्वं वक्तव्यं चेतनस्य चेतनत्वादेव उपादानत्वं न घटते इति न चेतनपदार्थः निरवयवो भवति निरवयवस्य उपादानत्वं एवं द्रव्योपादानत्वं न घटते इयम् उपपत्तिः आत्मा च निरवयवः अभ्युपगन्तव्यः निरवयवस्य आत्मनः द्रव्यं प्रति उपादानत्वं कथं परमाणोः अस्ति खलु परमाणुः अस्ति परन्तु आरम्भवादस्थले तत् सङ्गच्छते परमाणुः अस्ति निरवयवस्य द्रव्यं प्रति उपादानत्वम् अस्ति परन्तु परमाणुद्वयं योजयित्वा एकस्य परमाणुः अस्ति वा
एकस्य परमाणुः द्विणुकारम्भकत्वमस्ति वा? द्व्यणुकस्य कृते अस्ति। द्विणुकस्य कृते अवयवद्वयम् अपेक्षते खलु। आरम्भवादे अन्या रीति। एक एव परमाणुः परिणमते इति यदि वक्तव्यं तर्हि तस्य सावयवत्वं वक्तव्यं। परमाणुः स्वयं निरवयवोऽपि परमाण्वन्तरेण संयुनक्ति इति कृत्वा द्विणुकारम्भकत्वं सङ्गच्छते। परिणामवादे अन्या रीतिः। अयमेव एवम् अवस्थान्तरं प्राप्नोति इति यदा उच्यते तर्हि तस्य अवयवाः अपेक्षन्ते खलु, अन्यथा अवस्थान्तरप्राप्तिः कथम् इति यदि पृच्छ्यते तर्हि अयम् उपपत्तिविरोधः इति वक्तुं शक्यते। दृष्टान्तो नास्ति इति न। दृष्टान्तः किमर्थं नास्ति, तथा लोके भवितुं नार्हति इति कृत्वा। किमर्थं भवितुं नार्हति? चेतनस्य उपादानत्वं द्रव्यं प्रति उपादानत्वं न भवति। कुतः न भवति? चेतनस्य निरवयवत्वात्। तर्हि अन्ततो गत्वा कुत्र आगतं? निरवयवस्य द्रव्यं प्रति उपादानत्वं न सङ्गच्छते इति। निरवयवस्य एकमात्रस्य, एवं खलु? निरवयवस्य एकमात्रस्य वस्तुनः एकमात्रस्य इत्युक्ते एकरूपेण तत्र आरम्भवादं व्यावर्तयितुम् इदानीम् अनेन पृष्टं खलु। परमाणुः निरवयवः द्विणुकं प्रति उपादानं भवति इत्युक्ते अन्यसंयोगेन भवति। स्वयमेव अयमेव परिणमते इति न शक्यते इति यदि आगच्छति तर्हि अयम् उपपत्तिविरोधः इति प्रष्टुं शक्यते। तत् समाधीयते पश्चात्। किं समाधानम् अस्माकं किमपि नूतनं न, विवर्तोपादानत्वमेव वक्तव्यं। परिणममानस्तु पदार्थः अन्यः आनेतव्यः, माया कल्प्यते। मायावच्छेदेन अस्य उपादानत्वं वक्तव्यम्। अस्य परिणामो मास्तु। जातम्, उपपत्तिर्जाता। श्रुतम् उपपादयितुं यत्किञ्चित् कल्पनीयं चेत् कल्प्यताम्। तच्च कल्पनम् अपि श्रुतिमूलकं भवेत्। मायायाः कल्पनं श्रुतिमूलकमस्ति। मायां तु प्रकृतिं विद्यात्, मायाः उपादानत्वं च श्रावितं श्रुत्या एव। तर्हि मायावच्छेदेन अस्य विवर्तोपादानत्वम् इति व्यवस्थाप्यते। तर्हि कापि उपपत्तिविरोधो कोऽपि नास्ति, कोऽपि विरोधो नास्ति इति तु वक्ष्यते। एवञ्च दृष्टान्तो नास्ति इत्येतावन्मात्रेण दृष्टान्ताभावस्तु न उपपत्त्यभावः। उपपत्त्यभावः अन्यः, मानान्तरविरोधः अनुपपत्तिः, सा परिहर्तव्या। दृष्टान्तश्च वस्तुगत्या सिद्धिकारैः कः प्रदर्शितः? कालघटसंयोगः इति नैयायिकानां सन्तोषाय। एकस्यैव निमित्तकारणत्वं समवायिकारणत्वं च दृष्टं। कालघटसंयोगवत् इत्युक्तं। कालघटयोः संयोगः काले घटे च अस्ति। केन सम्बन्धेन? समवायसम्बन्धेन अस्ति। तर्हि कालघटसंयोगं प्रति कालस्य घटस्य च समवायिकारणत्वं वक्तव्यं। तर्हि कालस्यापि वक्तव्यं। कालः इदानीं कालघटसंयोगं प्रति समवायिकारणमिति जातं। साधारणकारणत्वं निमित्तत्वं च वक्तव्यं सर्वाधारत्वात्। एवञ्च कालिकसम्बन्धेन कालस्य निमित्तत्वं, समवायसम्बन्धेन उपादानत्वमिति दृष्टान्तश्च वर्तते इति वैशेषिकान् प्रति वक्तुं शक्नुमः। शब्दश्च ईक्षितु शब्दगम्यत्वात् तस्य अर्थस्य यथाशब्दमिह भवितव्यं। यथाशब्दं नाम यथा शब्दतात्पर्यं, तात्पर्य विषयीभूत अर्थः यथा लभ्यते तथा भवितव्यं। शब्दश्च ईक्षितुरीश्वरस्य प्रकृतित्वं प्रतिपादयति इत्यवोचामः। पुनश्च एतत् सर्वं विस्तरेण प्रतिवक्ष्यामः। एतत् सर्वम् एतद्विषये इदानीम् यदुक्तं तदेव। काचन उपपत्तिः वक्तव्या खलु। उपपत्तिविरोधः यः आशङ्क्यते तत्सर्वं पश्चात् निरूपयिष्यामः इति। इदमपि समापयामः अद्य। इतोपि 10 निमेषेषु अध्यायं समापयामः। एतदर्थं श्वः स्थातव्यमिति नास्ति। एकं स्वल्पम् अधिकरणम्। एतेन सर्वे व्याख्याताः व्याख्याताः इति व्याख्याताः इत्येव अर्थः। व्याख्याताः इति द्विरुक्तिस्तु अध्यायपरिसमाप्तिसूचनार्थः। ईक्षतेर्नाशब्दम् इत्यारभ्य प्रधानकारणवादः सूत्रैरैव पुनः पुनराशङ्क्य निराकृतः। तस्य हि पक्षस्य उपोद्बलकानि कानिचित् लिङ्गाभासानि वेदान्ते श्वापातेन मन्दमतीन् प्रतिभान्ति इति। मन्दमतीन् प्रति तत्र उपनिषत्सु
परीक्ष्यमाणासु अचेतनप्रधानवाद एव उच्यते इति तत्र तत्र प्रतीयते। अतः स एव पक्षः विस्तरेण अनूद्य निरस्तः। प्रधानकारणवादः स च कार्यकारण अनन्यत्वाभ्युपगमात् प्रत्यासन्नो वेदान्तवादस्य। स च वादः अचेतनप्रधानवादः कार्यकारण अनन्यत्वम् अभ्युपगम्य प्रवृत्तः। वैशेषिकादीनाम् आरम्भवादस्तु कार्यकारणयोर्भेदम् अभ्युपगम्य प्रवृत्तः, तस्मात् सः दूरनिरस्तः। अयं तु तथा न, अयं तु सन्निकृष्टः अस्माकं। कुतः कार्यकारणयोः अनन्यत्वम् अभ्युपगम्य प्रवृत्तो वर्तते इति कृत्वा तस्य किञ्चिदिव स्थानं लभ्यते उपनिषत्सु इति भाति। अतः वेदान्तवादस्य वेदान्ततात्पर्यार्थः यः वस्तुगत्या वर्तते तस्य सन्निकृष्टं मतम् इति कृत्वा तदेव निराकर्तव्यम्। देवलप्रभृतिभिश्च कैश्चित् धर्मसूत्रकारैः स्वग्रन्थेष्वाश्रितः तेन तत्प्रतिषेधे यत्नः अतीव कृतः न अण्वादिकारणवादप्रतिषेधे प्रतिषेधे यत्नः अतीव कृतः। तत्र कैश्चित् शिष्टैः अयं साङ्ख्यवादः उल्लिख्यमानः दृश्यते। तावन्मात्रं न, पुराणेषु प्रायेण सृष्टिनिरूपणकाले एते शब्दाः बाहुल्येन श्रूयन्ते। अचेतनं महत्तत्त्वम् अहङ्कारः पञ्चतन्मात्राणि एवमेव पुराणेषु प्रसिद्धिः। एतत् सर्वं दृष्ट्वा साङ्ख्यवाद एव तत्र सर्वेषाम् अभिमतः बहूनां। सोऽपि आर्षः, आर्षश्च वर्तते, आर्षो न इति न, आर्षस्तु अस्ति एव, ऋषिप्रणीतग्रन्थप्रतिपादित्वमस्ति, परन्तु श्रुतिविरुद्धमिति कृत्वा उपेक्ष्यते इत्येव। ऋषिप्रणीतमिति कृत्वा स्वीक्रियते इति नास्ति, श्रुतिविरुद्धं चेत् ऋषिप्रणीतमपि उपेक्ष्यते इत्येव। एवञ्च पुराणादिष्वपि एते शब्दाः यदा प्रत्यभिज्ञायन्ते तदानीमपि शब्दाः खलु प्रत्यभिज्ञायन्ते, तस्य अर्थस्तु साङ्ख्याभिमतरीत्या योजनीयः इति नास्ति। तस्मात् स्वतन्त्रम् अचेतनप्रधानमादाय सृष्टिर्न वर्णयितव्या इत्येव। जगन्मिथ्यात्वविरोधी सिद्धान्तः न आनेतव्यः। सः येन केनापि आनीयते चेत्, तद् ऋषिणा आनीयते चेदपि वेदान्तविरुद्धमिति उपेक्षणीयमेव स्मृत्यधिकरणन्यायेन। तेन तत्प्रतिषेधे यत्नः अतीव कृतः इत्युक्ते न अण्वादिकारणवादप्रतिषेधे। अण्वादिकारणवादोऽपि ऋषिणा आनीतः, कणादेन आनीतः वर्तते। यस्मात् देवलप्रभृतिः इदम् अयं पक्षः आनीतः, तस्मात् तत्प्रतिषेधे यत्नः कृतः। अण्वादिवादस्तु केवलं कणादेन उक्तः, गौतमेन अङ्गीकृतः, अन्येन केनापि ऋषिणा न अङ्गीकृतः। अणुकारणवादस्तु पुराणेषु नास्ति, धर्मशास्त्रे कुत्रापि न। धर्मशास्त्रेपि प्रसङ्गात् सृष्टिप्रक्रिया उच्यते, सृष्टिरुच्यते खलु धर्मग्रन्थेषु, मन्वादि स्मृतिषु अपि वर्तते आरम्भे। कुत्रापि अणुकारणवादस्तु नोक्तः। तस्मात् अणुकारणवादस्य स्थानं दातव्यमिति शङ्का एव न भवति। तेऽपि तु ब्रह्मकारणवादपक्षस्य प्रतिपक्षत्वात् प्रतिषेद्धव्याः। अण्वादिकारणवादोऽपि ब्रह्मकारणवादपक्षस्य प्रतिपक्षः इति कृत्वा प्रतिषेद्धव्य एव, सन्देहो नास्ति। परन्तु विशिष्य यत्नः तत्र न कृतः, कुत्र समन्वयाध्याये न कृतः। अग्रे करिष्यते, अग्रे अणुकारणवादस्य निराकरणाय अधिकरणं वर्तते। समन्वयाध्याये किमर्थं न कृतः इत्युक्ते, समन्वयाध्याये वेदान्ततात्पर्यविषयत्वेन यत् प्रतीयते तदेव खलु पक्षान्तरं प्रतिषेद्धव्यं। वेदान्तवाक्यानां जगत्कारणे ब्रह्मणि समन्वयं निष्प्रत्यूहं निरूपयितुं यदा अधिकरणानि प्रवर्तन्ते, तत्र वेदान्तवाक्यतात्पर्यत्वेन अणुकारणवादः क्वचित् उपलभ्यते चेत् तत् प्रतिषेद्धव्यं। तदर्थं विशिष्य अधिकरणम् आवश्यकं। साङ्ख्यपक्षः तथा साङ्ख्यपक्षः प्रतीयते। अतः तत्प्रतिषेधाय एव विशिष्य यत्नः कर्तव्यः इत्येकम्। अपि च यदि कस्यचित् मन्दमतेः तदपि प्रतीयते, अणुकारणवादोऽपि क्वचित् प्रतीयते, तर्हि तस्य प्रतिषेधाय इदानीं याः युक्तयः उक्ताः ताः पर्याप्ताः, युक्त्यन्तरं तु नावश्यकमिति, तदर्थं पुनः यत्नो न कर्तव्यः।
मन्दमतिष्वपि यः ईषद्बुद्धिमान् तस्य क्षमादाय अत्र अस्ति अत्र रत्नप्रभायां किञ्चित् उद्धृतं अणुकारणवादोऽपि क्वचित् प्रतीयते इति कथं वक्तव्यं शङ्का अस्ति वा अस्ति इति वदति तथा हि रत्नप्रभां पठामि छान्दोग्ये जगत्कारणत्वज्ञापनार्थं पिता पुत्रम् उवाच आसां वटधानानां मध्ये एकां भिन्धि इति भिन्ना भगवः इत्युवाच पुत्रः पुनः पित्रा किमत्र पश्यसि इत्युक्ते न किञ्चन भगवः इत्याह तत्र पिता अणिमानं न पश्यसि इत्युक्तम् अणिमा इति कृत्वा न पश्यति तर्हि अणुरेव सः अत एव तत् चक्षुरिन्द्रियगोचरो न भवति अत्र भिन्धि इत्यादिना किं भवतु अवयवविभागः क्रियताम् अवयवविभागे कृते यत् परिशिष्यमाणं चक्षुषा द्रष्टुम् अयोग्यं तदेव जगत्कारणमिति खलु उक्तम् अयमेव अणुकारणवादः इति सम्यक् अस्ति इति अणुकारणवादोऽपि कुत्रचित् प्रतीयते इति निरूपयितुं शक्यते अणिमा इति शब्दोऽपि तत्र अस्ति अणिमा इति अस्ति अणुः इत्यर्थे तथा च न किञ्चन शब्दात् शून्यस्वभाववादौ एवञ्च इदमपि अणुकारणवादः वर्तते इति कश्चित् वदेत् अन्यस्तु वदेत् शून्यमेव किमपि न पश्यामि इति वदति खलु सः तर्हि शून्यतैव कारणं शून्यकारणवादः बौद्धानां तदत्र उच्यते इति कश्चित् वदेत् अथवा गत्वा किमपि न पश्यामि तर्हि शून्यमेव जगत्कारणम् इत्यादि शून्यवादः स्वभाववादः कारणमेव नास्ति इति वादः इत्येवं रीत्या अनेके वादाः प्रसजति अणुशब्दात् परमाणुवादः इति एवं असदेव सौम्येदमग्र आसीत् अणोरणीयान् इत्यादि लिङ्गं द्रष्टव्यम् असदेव इत्यनेन असत्कारणवादः अणोरणीयान् इत्यनेन अणुकारणवादः एवं मन्दमतीनां प्रतिभाति यत्र कुत्रापि यदि प्रतिभाति तत्र तात्पर्यलिङ्गैः तत्र न तत् नाभिप्रेतमिति स्वयमेव ऊहनीयम् अतः प्रधानमल्ल निबर्हणन्यायेन अतिदिशति अतिदेशसूत्रमिदम् अतिदेशसूत्रम् इत्युक्ते प्रधानमल्लनिबर्हणार्थं प्रधानमल्लस्तु साङ्ख्यः तस्य निबर्हणार्थं याः युक्तयः निरूपिताः ताः युक्तय एव अण्वादिकारणवादानामपि निराकरणाय अतिदेष्टव्याः इति कस्यचित् भाति तर्हि अण्वादिकारणवादनिराकरणाय अपि ता एव युक्तयः अतिदेष्टव्याः इति अतिदेशं वक्तुम् इदं सूत्रम् अधिकरणम् एतेन प्रधानकारणवादप्रतिषेधन्यायकलापेन सर्वे अण्वादिकारणवादाः अपि प्रतिषिद्धतया व्याख्याताः वेदितव्याः व्याख्याताः इत्युक्ते प्रतिषिद्धतया व्याख्याताः इत्यर्थः यतः इदानीं वयं व्याख्यानं कर्तुं नोपविष्टाः तत्र मतान्तरप्रतिषेधाय खलु सर्वे इत्युक्ते प्रतिषेद्धव्याः ये पक्षाः ते किमर्थं व्याख्यायन्ते प्रतिषिद्धतया व्याख्याताः इत्यर्थः प्रतिषेधः कृतः इत्येव तेषामपि प्रधानवत् अशब्दत्वात् शब्दविरोधित्वाच्चेति अशब्दत्वं शब्दविरोधित्वं शब्दतात्पर्यविरुद्धत्वं वर्तते शब्दविरोधित्वादिति अशब्दत्वादिति व्याख्यानं वा स्वयमेव व्याख्यानं च इति समुच्चयः वर्तते अथवा मास्तु व्याख्यानमिति मास्तु अशब्दत्वात् इत्युक्ते शब्देन अप्रतिपाद्यत्वात् विरोधित्वाच्च शब्दान्तरविरुद्धत्वाच्च इत्येवं व्याख्याता इति पदाभ्यासः अध्यायपरिसमाप्तिं द्योतयति अध्यायपरिसमाप्तिः जाता इति श्रीमत्परमहंसपरिव्राजकाचार्य श्री मच्छङ्कराचार्य पूज्यपादकृतौ शारीरकमीमांसा भाष्ये प्रथमाध्यायस्य चतुर्थः पादः समाप्तः इति समन्वयाख्यः प्रथमोऽध्यायः इदानीं पूर्वं कर्मकर्तृविरोधः शङ्कितः खलु तत्र उपादानत्वं निमित्तत्वं च रूपद्वयं स्वीकृत्य सः परिहर्तुं शक्यते वा कृत्याश्रयत्वं उपादानत्वं केन रूपेण इत्युक्ते उपादानत्वेन रूपेण इति वक्तुं शक्यते वा न कृत्याश्रयत्वं कर्तृत्वं केन रूपेण इत्युक्ते निमित्तत्वेन रूपेण इति न शक्यते तदेव शक्यते तदेव निमित्तत्वम् अखण्डोपाधि इति वक्तव्यं
एकम् अखण्डोपाधिम् एकं सखण्डोपाधिं कृत्वा कर्मकर्तविरोधपरिहारः बहुधा दृश्यते लोके। एवं निमित्तकारणत्वम् इति अखण्डोपाधिः स्वीकर्तव्यः। परिच्छेत्तव्यः अंशः सखण्डः भवतु, परिच्छेदकश्च अवच्छेदकधर्मः अखण्डः न, परिच्छेत्तव्यः स अखण्डः, अवच्छेद्यः अखण्डः, अवच्छेदकश्च सखण्डः। एवं कर्तुं शक्यते। तथैव शक्यते इति अस्ति वा मानान्तरेण परिहारो? तद् अनेकथा वक्तुं शक्यते, क्लेशो नास्ति। इदमेव भवतु, किमर्थम् अनेकथा वक्तव्यम्, एवमेव अस्तु। ओम शन्नो मित्रः शन्नो शन्नो भवत्वयमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मास्मि त्वामेव प्रत्यक्षं ब्रह्मावादिशं मृतमवादिशं सत्यमवादिशं तन्नामावीत् तद्वक्तारमवीत् अभीमाम् आवीद् वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम सहना भुनक्तु